सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। सर्वेभ्यो नमो नमः। अद्य अहं संस्कृतस्य सामाजिकस्थितिः इति विषयं स्वीकृत्य स्वकीयं विचारम् अत्र प्रस्तुतं करिष्यामि। मित्राणि, सर्वप्रथमे अहं स्वकीयभाषणस्य चतुर्षु विभागेषु विभाजनं कर्तुम् इच्छामि। यथा संस्कृतस्य सामाजिकस्थितिः प्राचीनयुगे, संस्कृतस्य सामाजिकस्थितिः मध्ययुगे, संस्कृतस्य सामाजिकस्थितिः वर्तमानयुगे, पुनश्च संस्कृतस्थितिः अस्माकं आधुनिकयुगे। मित्राणि, यदा वयं पश्यामः प्राचीनयुगे, तर्हि अस्माकं संस्कृतभाषायाः स्वर्णिम खण्डः तु प्राचीनयुगे एव आसीत्। अस्माकं प्राचीनयुगे एव चत्वारः वेदाः, अष्टादश पुराणानि, षड्वेदाङ्गानि, सर्वेषां ग्रन्थानां रचना तु तस्मिन् युगे एव जातः। तत्र सामाजिकस्थितिः एतादृशी अपि अस्ति यत् एकः पुरुषः एव केवलं वेदमन्त्राणां निर्माणं न करोति, अर्थात् तत्र ऋषिकाः अपि सन्ति। वेदेषु अनेक मन्त्राः सन्ति, येषां मन्त्राणां रचनाकर्तृः तु काश्चित् ऋषिकाः वर्तन्ते। यदा वयं पश्यामः तर्हि तस्मिन् युगे अनेकेषु समाजेषु अपि संस्कृतभाषा आसीत्। अहम् अधुना एकां पङ्क्तिं स्मरामि। भारं न बाधते राजन् यथा बाधति बाधते। एतेन संवादेन वयं किं ग्रहीतुं शक्नुमः? एतेन संवादेन वयं चिन्तयितुं शक्नुमः यत् तस्मिन् समाजे एकः राजा, एको विप्रः, एकः सेवकः, सर्वेषां भाषा का अस्ति? सर्वेषां भाषा संस्कृतभाषा अस्ति। यतोहि तस्मिन् समये तु संस्कृत भाषा राजप्रश्रयं लभते। मित्राणि, एकः आनन्दवर्धनः कश्मीर प्रान्ते अस्ति, एकः वाचस्पतिमिश्रः मिथिलाप्रदेशे अस्ति, एकः मध्वाचार्यः कर्णाटकप्रदेशे अस्ति। सर्वेषां मातृभाषा भिन्नाः सन्ति। कश्मीर प्रदेशे कश्मीरी भाषा, मिथिलाप्रदेशे मैथिली भाषा, कर्णाटकप्रदेशे तु कन्नड भाषा, किन्तु सर्वेषां ग्रन्थानां भाषा का अस्ति? सर्वेषां ग्रन्थानां भाषा तु संस्कृतभाषा अस्ति। यतोहि प्रत्येकक्षेत्रस्य एका भिन्ना भाषा अस्ति, किन्तु आभारतस्य तु एका एव भाषा अस्ति। सा भाषा निश्चयेन निर्विवादेन संस्कृतभाषा एव अस्ति। यदा वयं मध्ययुगे आगमिष्यामः तर्हि निश्चयेन अनेक आक्रान्ताः मध्ययुगे अस्माकं देशे तु समागताः सन्ति। एकेन दुष्टेन अलाउद्दीन खिल्जी दुष्टेन अस्माकं विश्वप्रसिद्धं नालन्दा पुस्तकालयं तु दग्धं जातं। तस्मिन् पुस्तकालये अनेकानि पुस्तकानि आसन्, अनेके ग्रन्थाः आसन्, ते सर्वे ग्रन्थाः दग्धाः जाताः। किन्तु मित्राणि, अस्माकं विप्राः सन्ति, अस्माकं समाजे द्विजाः सन्ति, ये ब्राह्मणाः सन्ति, ते तु वाचिक परम्परामनुसृत्य स्वकीयकण्ठे एव सर्वेषां शास्त्राणां स्थानं कृत्वा अधुना अपि तेषां शास्त्राणां संरक्षणं कृतवन्तः। अतः एव तेषां कृते अस्माकं कर्तव्यमस्ति, अकैत्वं कर्तव्यं वयं व्याहरामः। मित्राणि, किन्तु तस्मिन् एव मध्ययुगे अहमेकं राजकुमारं स्मरामि। तस्य नाम अस्ति दाराशिकोः, पुनश्च तस्य आचार्यस्य नाम अस्ति पण्डित जगन्नाथः। मित्राणि, दाराशिको अस्माकं 52 उपनिषदां सः पार्शी भाषायाम् अनुवादं कृतवान्। तथा एव अनुवादं यूरोपदेशे अपि कृतवान्। अस्माकं संस्कृतेः विस्तारम् अभवत्, विश्वम् अस्माकं संस्कृतेः विस्तारम् अभवत्। यदा वयम् अधुना आधुनिकयुगे आगमिष्यामः तर्हि वयं किं पश्यामः मित्राणि? अस्माकं देशे ब्रिटिश् सर्वकारः आसीत्। तस्मिन् समये निश्चयेन अस्माकं सर्वेषां गुरुकुलानां तु व्यवस्था नष्टा जाता, मर्दिता जाता, किन्तु तस्मिन् समये अपि एषा परम्परा सुदृढ़ा एव आसीत्। यतोहि मित्राणि, तस्मिन् समये अनेक गुरुकुलाः पुनः अपि चलन्ति एव। अहं किन्तु तस्मिन् समये स्मरामि एकं महोदयं, तस्य नाम अस्ति विलियम जोन्स्। तेन अस्माकं संस्कृतभाषा एकं विश्वप्रसिद्धं नाटकम् अभिज्ञानशाकुन्तलम् आङ्ग्लभाषायां तेन अनुवादं कृतमस्ति। तत् अनुवादं पठित्वा संस्कृतभाषायां सामाजिकाः सहृदयाः वृद्धा जाताः। अधुना तु सम्पूर्ण विश्वं जानाति यत् संस्कृतभाषायाम् एकं लालित्यपूर्णं नाटकं वर्तते। अर्थात भाषाविज्ञानस्य योगदाने अपि अनेक प्राच्यविदामपि योगदानं वर्तते एव। अधुना यदा वयं वर्तमानसमये आगमिष्यामः, यदा अस्माकं देशः स्वतन्त्रः जातः, तर्हि अस्माकं देशे अनेक मनीषिणः चिन्तितवन्तः यत् अस्माकं देशे याः अपि संस्थाः सन्ति तासां सर्वेषां संस्थानां ध्येयवाक्यं किं भविष्यति? तासां सर्वेषां ध्येयवाक्यं तु निश्चयेन अस्माकं संस्कृतभाषायामेव भविष्यति इति अस्ति अस्माकं संस्कृतसामाजिकस्थितिः।
पुनश्च यदा वयं पश्यामः मित्राणि, अस्माकं देशे एका संस्था अस्ति, तस्याः नाम वर्तते संस्कृतभारती। संस्कृतभारती अधुना सरलसंस्कृतमाध्यमेन गृहे गृहे, गेहे गेहे, राज्ये राज्ये संस्कृतभाषायाः प्रचारं प्रसारं करोति एव। किञ्चित् समयपूर्वे एव अस्माकं दिल्ली सर्वकारस्य सहयोगेनैव एतस्मिन् देहलीनगरे एव किम् 8,100 शिबिराणां सफल आयोजनं वयं द्रष्टुं शक्नुमः। अधुना संस्कृतभाषायाम् अनेक चलचित्राणि सन्ति, अधुना संस्कृतभाषायाम् अनेक पत्राणि सन्ति, अधुना संस्कृतभाषायां तु किं वार्तावली कार्यक्रमाः भवन्ति, संस्कृतभाषा विस्तारं वयं वक्तुं शक्नुमः। अधुना यदि वयं संस्कृतस्य सामाजिकस्थितिम् अवलोकयामः तर्हि संस्कृतस्य कति स्थितयः सन्ति, यथा अस्ति शैक्षणिकस्थितिः, पुनश्च राजनैतिकस्थितिः, पुनश्च आर्थिकस्थितिः। यदि वयं शैक्षणिकजगति पश्यामः तर्हि मित्राणि, अधुना अस्माकं देशे संस्कृतस्य कृते 18 विश्वविद्यालयाः कार्यरताः सन्ति। तेषु सर्वेषु विद्यालयेषु 3 विश्वविद्यालयाः केन्द्रीयसंस्कृतविश्वविद्यालयाः वर्तन्ते। किन्तु तत्र किम् अस्ति मित्राणि, किं तेषु परिसरेषु संस्कृतभाषामाध्यमेन प्रचारं प्रसारं भवति वा? संस्कृतभाषायां सर्वे जनाः व्यवहारं कुर्वन्ति वा? यदि न कुर्वन्ति तर्हि तेषां निर्माणं तु किम् असिद्धम् अस्ति, तेषां निर्माणं तु विफलं जातम्। अतः एव तेषु परिसरेषु तु सम्पूर्णं संस्कृतभाषामाध्यमेनैव प्रचारं प्रसारं च भवेत्। यदा वयम् आर्थिकदृष्ट्या पश्यामः तर्हि निश्चयेन अस्माकं संस्कृतभाषायाम् आर्थिक अवसराः तु न्यूनाः सन्ति। तर्हि किं करणीयं? तेषाम् अवसराणां विकासं करणीयं। ये अपि संस्कृतज्ञाः सन्ति तेषां पार्श्वे विज्ञानस्य ज्ञानं भवेत्। विज्ञानसंस्कृतयोः द्वयोः मिश्रणं कृत्वा निश्चयेन अनेक अवसराणां वयं निर्माणं कर्तुं शक्नुमः। यदा वयं राजनीतिकविषये चिन्तनं कुर्मः मित्राणि, तर्हि तु भवन्तः पश्यन्तु, अस्माकं लोकसभायाम् अध्यक्षपीठात् अस्माकं अध्यक्षवर्यः ओम बिरला महोदय कथयति यत् भारतज्ञानं संस्कृतं विना भवितुं न शक्नोति। अनेक सांसदवर्याः अपि संस्कृतभाषायामेव शपथं स्वीकुर्वन्ति स्म। एतैः गतिविधैः संस्कृतस्य किं प्रचारं भवति, पुनश्च प्रसारं भवति। इति अस्ति मित्राणि अस्माकं संस्कृतस्य सामाजिकस्थितयः। अन्ते अहमिति वक्तुमिच्छामि, भारतस्य प्रतिष्ठित्वे संस्कृतं संस्कृतिस्तथा। संस्कृतं विना भारतं नास्ति, संस्कृतं विना भारतस्य आधारं नास्ति। यावत् पर्यन्तम् एतस्मिन् देशे संस्कृतभाषायाः प्रचारं प्रसारं न भविष्यति, तावत् पर्यन्तं भारतं सुसंस्कृतं न भविष्यति। अतः आगच्छन्तु वयं प्रथमं प्रयासं करिष्यामः। प्रथमे अस्माकं गृहं भवेत् संस्कृतगृहं, पुनः तु स्वयमेव एतत् राष्ट्रमपि संस्कृतराष्ट्रं भविष्यति इति उक्त्वा स्वकीयां वाणीं विरमामि। धन्यवादः, सादर नमस्कारः।